नारायणा अखिलगुरो भगवन्नमस्ते नारायणीयम् दशकम् नाल्पद् पूतनामोक्षम् तदनुनन्दमममन्दशुभास्पदम् नृपपुरीम् करदानकृदे गदं समवलोक्य जगादबवल्पिता पिति स ससखाय जनोद्यमः अयि सहे तव बालकजन्म माम् सुहयतेऽद्य निजात्मजन्मवद् इधि भवल् पितृताम् व्रजनाय के समधिरोप्य इह च ते खगसीम्नि तदोग्लभु गम्यताम् इति च तद् ध्वजसावचनायको भवतपायबियादृतमाययौ अवसरे गलु तत्र च काचन प्रचपदे मधुराकृतिरङ्गना तरलशल्प

उवदिभिः प्रदिरोदुमपारिता स्तनमसौ भवनान्दनिषे दुषी प्रददुषी भवदेकपदात्मने समधिरुह्य तदङ्गमशङ्गिदः त्वमदबालकलोपनरोषिदः मखदिवाम्रफलम् कुशमण्डलम् प्रतिचुचूषिदुर्विशदूषिदम् असुभिरेव समन्दयदि त्वयि तनमसौस्तनितो बमनिस्वना निरपदल्बयदायिनि प्रविसार्य भुजाबुभौ भयदघोषण भीषण विग्रह श्रवणदर्शनमोहितवल्लवे व्रजपदे तदुरस्थलखेलनम् ननुभवन्दमगृण्णद गोपिकाः भुवनमङ्गल नामभिरेवते युवतिभिर्बहुधा कृदरक्षणः त्वमयिवादनिकेदननाद माम् अगदयन् सेवकम् नारायणा अखिलगुरो भगवन् नमस्ते सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्द गोविन्द हरे कृष्णा भुवायुरप्पा నారాయణ నారాయణ నారాయణ